वर्तयेद् तस्मां ब्राह्मणो वसध्ये नावरुध्यः यदि ब्राह्मणं न वृन्देद् दर्भस्तम्भे होतव्यम् अग्निवान् वै दर्भस्तम्भः अग्नावेवास्याग्निहोत्रं हुतं भवति दर्भागस्तनात्यासीद यद्दर्भान्नत्यासीद यामेवाग्नावागुदिं जुहुयात् तामत्यासीद तस्मादर्भानात्यासीदव्याः यदि दर्भान्न वृन्देद् अप्सु होतव्यम् आपो वै सर्वा देवताः देवतास्वेवास्या अग्निहोत्रं हुतं भवति आवस्तु न वर्षक्षेद यदाववर्षक्षेद यामेवाप्स्वाहुतिं जुहुयात् तं वर्षक्षेद तस्मादावो न वर्षक्षयाः मेद्या च वाहेदस्या मेद्या च धनुवो सगुं सृजेते यस्याहिदाग्नेरग्नेरन्यैरग्नवीरग्नय सगुं सृज्यन्ते अग्नये विचये पुरोडासमष्टाकबालं नर्ववद मेद्यां चैवास्यां मेद्यां च धनुवो व्यावर्धयति अग्नये वृतपते पुरोडासमष्टाकबालं नर्ववद अग्निमेव वृतपते त्वं स्वेन पाकते येनोपधावति स एवैनं वृतमालम्बयति सर्वग्स्रवन्तमहतमः अग्निरिन्द्रस्त्वष्टा बृहस्पतिः पृथिव्यामवचुच्चोदयितद् नाभिप्राप्नोति निर्हृदिं परासैः प्रेतो वा येदद्वाजिनमाशिदाग्ने यदग्निहोत्रं यद्यत्स्रवेद् रेदोऽस्य वाजिनग्स्रवेद् गर्भक्स्रवन्तमहतमहृत्याः रेत एवास्मिन् वाजिनगुं ददाति अग्निरित्याह अग्निर्वेरेतोताः रे एत एव ददति इन्द्र इत्याह इन्द्रियमेवास्मिन् ददाति त्वष्टेत्याह तुष्टा वै पशूनामिदोणानागुं रूपकृते रूपमेव वसुषु ददाति बृहस्पतिरित्याह ब्रह्म वै देवानां बृहस्पतिः ब्रह्मणैवास्मै प्रजा प्रजनयते पृथिव्यामवशुच्चोदयितदित्याह दित्याह अस्यामेवैनं प्रतिष्ठापयति नाभिप्राप्नोति निर्हृदिं परासैरित्याह रक्षसामवहत्यै या पुरस्ताः प्रस्रवन्ति उपरिष्टा सर्वदश्चयाः ताभिरश्मि पवित्राभिः श्रद्धां यज्ञमारभे देवा कादुविदः कादुं यज्ञाय विन्दद मनःस्पतिना देवेन वाता यज्ञं प्रयुज्यतां तृतीयस्यै दिवः गायत्र्या सोमावृतः सोमपीताय सन्नयितं पकळमन्दरमाददे आपो देवी शुद्धास्त इमामाद्राणि सुन्दद वदाङ्ग्याय देवानां पर्णवल्कमुदसुन्दद भयो गृहेषु भयो अग्नियासु भयो वत्सेषु भय इन्द्राय हविषे आन्द्रयस्व गायत्रे पर्णवल्केन भय सोमं करोद्भिमाम् अग्निं गृह्णामि सुरदं यो मयो भूः य उद्यन्तमारोहति सूर्यमग्ने आदित्यं ज्योतिषां ज्योतिरुत्तमं स्वयज्ञाय रमतां देवताभ्यः वसो रुद्रानादित्यान् आन्द्रेण सह देवताः ता पूर्वपरिगृह्णामि स्वायतने मनीषया इमामूर्जं पञ्चदशीं ये प्रतिष्ठाः तान् देवान् परिगृह्णामि पूर्वः अग्निं हव्यवाटिकतान्नं वहद पौर्णमासगुं हविर्दमेषां मयि अमावास्यं हविर्दमेषां मयि अन्तराग्ने पशवः देवसगुं सतमागरम् आगमन् तान् पूर्वपरिगृह्णामि स्वायतने मनीषया यः प्रजा पुष्परूपा रमन्ताम् अग्निं गृहपतिमभिसंवशानाः तां पूर्वपरिगृह्णामि स्वायतने मनीषया यः पशवो विश्वरूपा रमन्ताम् अग्निं गृहपतिमभिसंवशानाः तान् पूर्वपरिगृह्णामि स्वायतने मनीषया अयं पितॄणामग्निः अवां या पितृभ्यः तं पूर्वपरिगृह्णामि अविषं न पदुं करदे